भ्यो पावका न सरस्वती वाजेभिर्वाजिनीवती यज्ञं वस्तु धिया वसुः प्रणो यत्सत्वर्यमा प्रपूषा प्रसरस्वती प्रवाग्देवी ददातु नः अर्यमणं बृहस्पतिमिन्द्रं दानाय चोदय वाचं विष्णु गुं सरस्वती गुं सवितारं च वाचनम् हरिः ओम। परमसम्मान्याः दरभंगा कामेश्वर सिंह दरभंगा संस्कृत विश्वविद्यालयस्य आचार्याः यदुवीर सिंह महोदयाः अन्येपि समुपस्थिताः महानुभावाः छात्राः छात्राश्च सर्वेभ्यो नमो नमः। अद्य अस्माकम् आलोचनायाः विषयो वर्तते तत्र वैदिकवाङ्मय वर्णविषयाः। तर्हि भवन्तः पश्यन्तु, वेदः भवति अखिल ब्रह्माण्डस्य ज्ञानदीपः। तत्र किं नास्ति इति न, तत्र सर्वं विद्यते, ज्ञानं विज्ञानं सर्वमेव विद्यते। अर्थात् वेदात् सर्वं प्रसिद्ध्यति इति वचनानुसारं यत्किमपि विश्वस्मिन् विश्वे वर्तते तत् सर्वमेव वेदमूलकमेव अस्ति। तत्र विश्वस्य सृष्टिः कारणमपि अयं वेदः। अर्थात् वेदेन अस्य विश्वस्य सृष्टि स्थिति लयोपि भवति इति ज्ञायते। अत्र वेदः इत्युक्ते मन्त्राणां समूहः। मन्त्राणां समूहः नाम संहिता। तत्र वेदः द्विधा विभज्यते। मंत्र ब्राह्मणेर वेद नामधेयम् इति आपस्तम वचनानुसारं ज्ञायते। वेदस्य भागद्वौ स्तः, एकः भवति मन्त्रभागः, अपरस्य वर्तते ब्राह्मणभागः। तत्र ब्राह्मणरूपो वेदभागस्तु संहिताभागस्य व्याख्यारूपो वर्तते। अर्थात् यत्किमपि मन्त्र अनुष्ठान स्मारकाः मन्त्राः अनुष्ठानस्य स्मारणं कारयति। वेदमन्त्राणां माध्यमेन संहिताभागे किं भवति, अनुष्ठानस्य स्मरणं भवति, परन्तु तस्य व्याख्या कुत्र भवति न ब्राह्मणभागे। तर्हि का आवश्यकता अस्ति ब्राह्मणभागस्य? यदि मन्त्रभागे तु व्याख्यानं जातमेव, तत्र मन्त्रभागे तु स्मरण जातं। किमर्थं न, वेदः भवत्येव यज्ञपरकः। तत्र मुख्य उद्देश्यं किम् अस्ति वेदस्य? वेदस्य मुख्य उद्देश्यम् अस्ति यज्ञ सम्पादनं। यज्ञ सम्पादनं नाम किं न, यज्ञ सम्पादनं नाम ब्रह्म सम्पादनं। ब्रह्म सम्पादनम् इत्युक्ते तत्र विश्वस्य यत्किमपि सर्वं तत्त्वं यानि तत्त्वानि सर्वाणि सन्ति तानि सर्वाणि तत्त्वानि एव ब्रह्म सम्पादनाय प्रतिष्ठितानि। एतदर्थं तत्र ब्रह्म सम्पादनाय एव तद् यज्ञ सम्पादनं नाम ब्रह्म सम्पादनं। ब्रह्मो वै यज्ञः, तर्हि यज्ञो वै विष्णुः, तस्य सम्पादनार्थम् एव वेदस्य आविर्भावः। तर्हि अत्र प्रश्नः आगच्छति, यदि मन्त्राणां माध्यमेन यदि वयं तत्र यज्ञानुष्ठानं कर्तुं शक्नुमः तर्हि अस्माकं स्मरणम् एव मन्त्रमाध्यमेन भवति, तर्हि ब्राह्मणभागस्य क्या आवश्यकता? यतोहि ब्राह्मणभागस्य व्याख्यारूपो वर्तते। कदाचित् भवतु नाम मन्त्रभागे तत्र स्मरणं भवति, पूर्वप्रथस्य इति मन्त्रभागं श्रुत्वा कति कश्चन यदि किं प्रथनीयं, कथं वा प्रथनीयं, को वा प्रथयिष्यति इति मनसि बहवः शङ्का आगमिष्यति। तदर्थमेव ब्राह्मणभागस्य आविर्भावः। अर्थात् ब्राह्मणभागे तत्र स्पष्टं करोति, पूर्णासं प्रथयति, अश्वशुभवत् पथयति, यजमानः पथयति। तत्र अनेन प्रकारेण स्पष्टं भवति ब्राह्मणभागे। एतदर्थं तत्र ब्राह्मणभागः वर्तते, तत्र मन्त्रभागस्य व्याख्यारूप। परन्तु यदि वयं पश्यामः, वेदः तु आदौ एक एव आसीत्। महर्षिणा वेदव्यासेन तस्य 4 विभागाः कृताः, यथा ऋग्वेद, यजुर्वेद, सामवेद, अथर्ववेदस्य इति। विभागकरणस्य इदमेव कारणं वर्तते, तत्र वेदः भवति यज्ञप्रधानः। तत्र यज्ञकर्मणि कति ऋतुजः भवन्ति न, 4 ऋतुजः भवन्ति। तत्र ऋग्वेदस्य होता नामक ऋत्विक् सः देवानाम् आवाहनं करोति। अपरश्च यजुर्वेदस्य ऋत्विक् अध्वर्युः, सः किं करोति, देवानां कृते तत्र हविप्रदानं करोति। अध्वर्यु, अध्वर नाम यज्ञं, तस्य नेता अध्वर्युः नेता वा अध्वर्यु, अध्वरं युनक्ति इति अध्वर्यु। अध्वर्यु तत्र यजुर्वेदस्य ऋत्विक् भवति। अनेन प्रकारेण सामवेदस्य ऋत्विक् भवति उद्गाता, ऊर्ध्वं गायति इति उद्गाता। सः एव किं करोति, सामगानमाध्यमेन तत्र देवानाम् आवाहनं करोति।
देवानां कृते एव तत्र गानं स्तुतिं करोति। पुनश्च अथर्ववेदस्य ज्ञाता ब्रह्मा नामक ऋत्विक किं करोति? ब्रह्मा नामक ऋत्विक पर्यवेक्षणं करोति। अनेन प्रकारेण तत्र वेदेषु चत्वार एव ऋत्विजः भवन्ति। तान् लक्ष्यीकृत्य एव वेदेषु चतुर्षु संहितासु विभागः कृतः। एवं वेद विभागं कृत्वा पुनश्च सः किं वेदव्यासेन पैल वैशंपायन जयमिनी सुमन्त्वादि शिष्येभ्यः क्रमशः ऋग्वेदं यजुर्वेदं सामवेदं अथर्ववेदं च उपदिष्टवान्। इदानीं वयं पश्यामः तत्र ऋग्वेद संहिता विषये वयं पश्यामः। तत्र ऋग्वेद संहिता अस्तु न किमस्ति न ऋग्वेद संहिता चतुर्षु वेदेषु प्रथम वेदो वर्तते। अतीव प्राचीनतम वेदः। आकार दृष्ट्या ऋग्वेदस्य ऋग्वेदः भवति सर्वेषु वेदेषु बृहत्तमः। तत्र ज्ञान कर्म उपासना भेदेन तत्र वेदत्रयां ऋग्वेदस्य ज्ञान प्रधानत्वात् सर्वाधिकं महत्त्वं विद्यते। ऋग्वेदे अन्येषां बहूनां विषयाणां बहूनां सिद्धान्तानां प्रतिपादितं वर्तते। संपूर्ण मानवजातेः कल्याणार्थं सदुपदेशाः तत्र ऋग्वेदे प्रदत्ताः सन्ति। ऋक् शब्दस्य अर्थो भवति ऋक् शब्दस्य अर्थो भवति स्तुति। रुच्यते स्तूयते यासा ऋक् अर्थात छन्दोबद्ध मंत्राः तत्र श्रूयन्ते वर्तन्ते। तत्र कथम् इत्युक्ते तत्र छन्दोबद्ध मंत्राः तत्र अग्निमीले पुरोहितं यज्ञस्य देवऋत्विजं होतारं रत्नधातवं पश्यतु। अत्र गायत्री छन्दसः तत्र अयं मन्त्रः अस्मिन् सूक्ते गायत्री छन्दसः तत्र प्रयोगो दृश्यते। प्रथम मंत्रे किमस्ति 16 अक्षराणि प्रथम पादे, द्वितीय पादे 8 अक्षराणि आहत्य 24 अक्षराणि सन्ति। द्वितीय मंत्र में स पूर्वेभिः ऋषिभिरिड्य उत नैरुत स देवां यः वक्ष्यति अत्रापि 24 अक्षराणि। अनेन प्रकारेण तत्र संपूर्णं तत्र सूक्ते तत्र छन्द माध्यमेन तत्र आबद्ध वर्तते। कदाचित् एक मंत्र न्यूनं भवति चेत् तर्हि तत्र निच्युत भवति, निच्युत गायत्री भवति। एकं पदं वा एकम् अक्षरं यदि अधिकं भवति चेत् भूरि गायत्री भवति। अक्षरद्वयं न्यूनं भवति चेत् विराड भवति। अक्षरद्वयम् अधिकं भवति चेत् स्वराड भवति। परन्तु तत्र सर्वत्र एव तत्र छन्दोबद्ध मन्त्राः दृश्यन्ते किल। अनेन प्रकारेण तत्र ऋक् शब्दस्य ये वर्तते। अस्य ऋग्वेदस्य उत्पत्तिः कदा जाता कथं वा जाता इति प्रसङ्गे यदि वयं पश्यामः पुरुषसूक्ते श्रूयते तस्मात् यज्ञात् सर्वहुतर्चः सामानि जज्ञिरे छन्दा गुंसि जज्ञिरे तस्मात् यजु तस्मात् अजायत। अर्थात यज्ञ तत्र मनसा जज्ञात् पुरुषसूक्ते श्रूयते परमात्मनः मनसा जज्ञात् इयं आदौ परमात्मा एक एव आसीत् एकोऽहं प्रजायं बहु प्रजायते इति मनसि जिज्ञाय तत्र स्वयं परमात्मा परमेश्वरः सृष्टिरचना कृता। तत्र सृष्टि संरक्षणार्थं सृष्टि सम्यक् परिपालनार्थं तत्र चतुर्णां वेदानां उत्पत्तिर्जाता। परन्तु तत्रापि यज्ञकर्मणि ऋग्वेदस्य प्राधान्यम् अधिकं वर्तते। किमर्थम् इत्युक्ते तत्र यत् अन्येषां तत्र प्रयोगो भवति चेत् शिथिलं भवति। परन्तु यत् रुचा तद् दृढं। यत् रुचा यद्वै यज्ञस्य साम्ना ईर्षा क्रियते शिथिलं यत् रुचा तद् दृढं। तत्र अर्थात् यत् रुचा तद् दृढं। तत्र अनेन प्रकारेण ऋग्वेदस्य महत्त्वं वर्तते। तत्र तत्रापि ऋग्वेदः द्विधा विभज्यते। अष्टकक्रमेण मण्डलक्रमेण अष्टकक्रमेण अष्टकेषु तत्र विभक्तो भवति। मण्डलक्रमेण यदि पश्यामः चेत् 10 मण्डलानि सन्ति। अनेन प्रकारेण तत्र मन्त्राणां विषये यदि चर्चयामः तत्र बहु कालो भविष्यति। इदानीं साक्षात् अग्रे चलामः। तथापि यदि मण्डलानुसारं इदानीं मण्डलक्रमः एव सर्वत्र एव प्रचलनं भवति। तत्र अस्य ऋग्वेदस्य अपरं नाम वर्तते दशतै। दशतै इति कथ्यते। सम्पूर्णं ऋग्वेदे तत्र 85 अनुवाकाः सन्ति। 17 एकसहस्र संख्यकानि सूक्तानि एव सन्ति खिलसूक्तानि विहाय। खिलसूक्तानां संख्या वर्तते 11 सूक्तानि वर्तन्ते। तत्र फैमिली बुक्स अपि ये वैदेशिकाः सन्ति ते ऋग्वेदं फैमिली बुक इति नाम्ना एव सम्बोधयन्ति। तत्र किमर्थम् इत्युक्ते अत्र प्रथममण्डलतः आरभ्य दशममण्डलं यावत् प्रत्येकस्य मण्डलस्य सम्बन्धः केनचित् ऋषिणा साकं वर्तते। यथा प्रथममण्डलस्य ऋषिः अस्ति शतार्जुनः, द्वितीयमण्डलस्य गृत्समदः, तृतीयस्य किमस्ति विश्वामित्रः,
चतुर्थस्य वामदेवः, पंचमस्य अत्रिः, षष्ठमण्डलस्य भरद्वाजः, सप्तममण्डलस्य वसिष्ठः। अनेन प्रकारेण अष्टममण्डले किं भवति? अष्टममण्डले केवलमेव पवमानपर्ग तत्र काणसम्बन्धितमन्त्राणां, काणऋषिसम्बन्धितमन्त्राणां तत्र दर्शनं दृश्यते। अपरं नवमण्डले पवमानसूक्त, पवमानसम्बन्धितमन्त्राः दृश्यन्ते। दशमण्डल तु अर्वाचीनं वर्तते। अनेन प्रकारेण तत्र प्रत्येकस्य मण्डलस्य सम्बन्धः केनापि ऋषिणा साकं वर्तते। एतदर्थमस्य नाम फामिल् बुक् इति कथ्यते। अस्य वेदस्य पदपाठकारः वर्तते साकल्यः। साकल्यस्य पदपाठ कृतवान्। तत्र इदानीं तत्र ऋग्वेदस्य शाखा 21 शाखाः वर्तन्ते। महर्षि पतञ्जलिः स्वकीय महाभाष्ये पस्पशान्निके उक्तं तत्र 21 शाखाः इति। ऋग्वेदस्य 21 शाखाः वर्तन्ते। तासु शाखासु इदानीं 5 शाखाः एव तत्र दृश्यन्ते। शाकल, वाष्कल, आश्वालायन, सांख्यायन, माण्डुकायन। तत्रापि शाकल शाखाया पूर्णतया तत्र तुष्टिपथे आगच्छति। इदानीं मम पार्श्वे सांख्यायन शाखाया तत्र पुनः संपूर्णं वर्तते। महर्षि सान्दीपनि राष्ट्रीय वेद विद्या प्रतिष्ठानतः सांख्यायन शाखाया तत्र प्रकाशनं जातम्। अन्यत्र आश्वालायन, भास्कर तत्र संपूर्ण रूपेण कुत्रापि न दृश्यते, किञ्चित् न्यूनता अपि वर्तते। भवतु नाम ऋग्वेदस्य पठन पाठनम् अत्र सर्वत्र एव शाकल शाखाया भवति। अत्र इदानीं पश्यामः ऋग्वेदस्य वर्णविषयाः के सन्ति। ऋग्वेदः भवत्येव विश्व संस्कृत साहित्यस्य प्राचीनतम ग्रन्थः तत्र ऋग्वेदः। ऋग्वेदस्य प्रारम्भः आदौ अग्निमीले पुरोहितमिति मन्त्रेण एव प्रारम्भो भवति। अग्निमीले पुरोहितं यज्ञस्य देवऋत्विजं होतारं रत्नधातमम्। अत्र पश्यतु, अग्निमीले पुरोहितं, तत्र आदौ अग्निदेवस्य विषये चर्चा वर्तते। किमर्थम् इत्युक्ते तत्र प्रायतः वैदिक वामे यदि वयं पश्यामः तर्हि ऋग्वेदे प्रायतः देवानां विषये एव चर्चा भवति। देवानां बहुविधानां देवानां विषये चर्चा भवति। तेषु अग्निदेवस्य कृते एव 200 अर्थात् 200 सूक्तानां तत्र चर्चा वर्तते। तत्रापि आदौ प्रारम्भो भवति अग्निसूक्तेन सह। ऋग्वेदस्य प्रारम्भो भवति अग्निमीले पुरोहितं यज्ञस्य देवऋतं होतारं रत्नधातमम्। अर्थात् अस्य अग्निसूक्तस्य प्रथम मंत्रः अग्निदेवस्य किमर्थम् इत्युक्ते न अग्निरेव सर्वा देवता। सर्वत्र यत्र कुत्रापि पश्यतु सर्वत्र अग्नेः सत्ता विद्यते। अग्निं विहाय किमपि नास्ति। जलं भवतु जलेपि अग्निः अस्ति, आदित्यं भवतु आदित्यमेव अस्ति। पृथ्वीलोके अपि तत् पार्थिवाग्निरूपेण वर्तते। बडवानाळे अग्नौ जलोपि बाणवा अग्निरूपेण स्तूयते, पुनः धावाग्निरूपेण स्तूयते। प्रस्तरखण्डेषु अपि अग्नि वर्तते। अनेन प्रकारेण यदि वयं पश्यामः आरम्भे सृष्टेः प्रारम्भे किमस्ति, अग्नि एव उपस्थितः आसीत्, अन्य किमपि नासीत्। हिरण्यगर्भः समवर्तताग्रे भूतस्य आतपतिरेक आसीत्। तत्रापि बिग् ब्याङ्ग् मतवादं यदि वयं पश्यामः तत्र पश्यतु आदौ किमपि नासीत्, केवलम् एकमेव तत्त्वम् आसीत्। किमस्ति न अग्नितत्त्वम्। अग्नितत्त्वमेव आसीत्। चैत्येन तत्र किमस्ति न प्रारम्भे अग्नि एव उपस्थितः आसीत्, तथा चैत्येन यज्ञं कार्यं प्रारब्धम्। इदमेव जाग्निक वा यज्ञाग्नितत्त्वं, यत् यज्ञाग्नितत्त्वं वर्तते तत् तत्त्वं सृष्टुत्पत्त्यौ स्थितौ च अतितरं कारणं भवति। अर्थात् यत् यज्ञं तत्त्वं वर्तते तत् तत्त्वमेव सृष्टुत्पत्त्यौ प्रथम कारणं भवति। एतदर्थं तत्र श्रूयते यज्ञेन अस्य जगतः पालनं भवति, अस्य जगतः सृष्टिर्भवति। दश पूर्णमासाभ्याम् अस्य जगतः सृष्टिर्भवति। अग्निहोत्रेण अस्य विश्वस्य पालनं भवति। सोमेन देवाः जायन्ते, सौत्रामण्या मानवाः, राजसूयेन क्षत्रिवलं, वाजपेयेन अन्नानि जायन्ते। अर्थात् यज्ञ एव भवति तत्र विश्वसृष्टेः मूलकारणं। तत्रापि यज्ञकर्मणि आदौ अग्निदेवस्य स्तुतिर्भवति। यज्ञकर्मणि अग्निदेवमेव तत्र मुख्यरूपेण भवति। सर्वे देवाः अनेनैव अनुप्राणिताः भवन्ति, अग्निदेवेन तत्र अनुप्राणिताः भवन्ति। एतदर्थं श्रूयते अग्निरेव सर्वा देवता इति ऐतरेय ब्राह्मणम्। अतः ऋग्वेदेऽपि पुनः श्रूयते अग्निः पूर्वेभिः ऋषिभिरीड्य उत नूतनैरुत स देवाम् एह वक्ष्यति। अर्थात् अयम् अग्नि न तु केवलम् इदानीन्तन समाजे एव तत्र वा वैदिक मन्त्रमाध्यमेन एव स्तूयते, अपि च पूर्वकालीन स्थितिरपि ऋषिभिः अवगतम् आसीत्। अयम् अग्निः
तथा अस्य कल्पस्य ऋषिभिः अपि अवगतोऽस्ति अस्ति अयं च सर्वेभ्यो देवेभ्यो प्राप्तोऽस्ति अला अभिप्रायम् अस्ति यत् अयम् अग्निः देवता निर्माणे स्वयोगदानं ददाति कथम् योगदानं ददाति इत्युक्ते तत्र दृश्यते हे अग्नि त्वं दोषरहित यज्ञं सर्वेषु स्थानेषु कुर्वन् आस्ते तद् यज्ञः देवान् प्रति गच्छति अर्थात तदेव निर्माण कार्यं देवा अग्रे चालयन्ति एतदर्थम् अग्निदूतं पुरोदधे हव्यवाहम प्रवृते देवाम् आसादयादिह अर्थात यज्ञ कर्मणि अग्ने स्थानं महत्वपूर्ण एतदर्थं वर्तते तत्र अग्नौ यत् किमपि अस्माभिः दीयते तत् सर्वम् आदित्यलोकं गच्छति आदित्यात् वृष्टिः जायते वृष्टे अन्नं भवति अन्नात् प्रदाः जायन्ते अर्थात अग्नेः स्थानं महत्वपूर्णम् अत्र वर्तते तत्रापि इमे देवाः तत्र अग्नि किं भवति यदा अग्नि देवानां प्रति तत्र हविं प्रापयति तथा देवाः सम्भूय तत्र निर्माण कार्यं सम्पादयन्ति अनेन स्पष्टं भवति आदौ अग्निना देवाः निर्मीयन्ते तथा इमे देवाः स्वस्वकार्यम् अग्रे चालयन्ति एतदर्थं यज्ञकर्मणि देवानुद्दिश्य हवि प्रदीयते तथा यदंगदासु श्वेतमग्नेः भद्रं करिष्यसि तवेतत्सत्यमङ्गिरः अर्थात अयमेव अग्निः मनुष्यस्य अंगेषु वर्तते मनुष्येषु अंगेषु वर्तते कथम् इत्युक्ते भगवान् स्वयं श्रीकृष्णः अपि गीतायाम् उक्तो अहं वैश्वानरो भूत्वा प्राणिनां देहमाश्रितः अनेन स्पष्टं भवति अयमेव अग्निः मनुष्येषु अंगेषु अपि वर्तते अत्रायं यदा सत्यरूपेण विद्यमान स्वभाववान् भवान् वर्तते मनुष्य शरीरे द्वे शक्ति कार्यं कुरुतः एका इन्द्रियेषु अस्ति यं सदा सत्य रूपाय अर्थात निरन्तरमेव कार्यशः न भवति तदतिरिक्त अग्नि अस्ति जः मानव शरीरे कार्यं करोति हृदये तंत्रादिषु अपि कार्यं करोति अयमेव द्वितीयो अग्निः आद्य अग्नि वर्तते बा भाड़वा जो इसका वैश्वानर अग्नि इति नाम्ना ज्ञायते अयम् आजीवनं कार्यं करोति अस्य कर्म एव पंच अवयवः इत्युक्ते प्राण अपान व्यान उदान शवान पंचवायवः सन्ति तत्र अयमेव अग्नि एतदर्थं तत्र भगवता इति श्रीकृष्णेन उक्तं तत्र रचनाकर्मणि अग्निः रचनाकर्मणि सम्पद्यमानानां यज्ञानां रक्षिता हला ऋततत्त्वानां प्रकाशक अस्ति ऋत शब्दस्य को अर्थः ऋतं च सत्यं च विद्यात् तपसधिजायत ऋतं सत्यं तत्र पर्यवाचक शब्दं नास्ति ऋतम् इति शब्दस्य अर्थः भवति शाश्वत नियमः सत्यम सत्यस्य अपि व्याख्यां यदि कुर्मः चेत् तर्हि तथैव भवति परन्तु ऋतं च सत्यं च विद्यात् तपसधिजायत अनेन प्रकारेण तत्र सृष्टिः निर्माणे अग्नितत्त्वस्य महत् योगदानं विद्यते एतदर्थम् अग्निसूक्तेन तत्र ऋग्वेदस्य प्रारम्भो जातः किमर्थं न अग्निदेव संबंध सूक्तेषु ऊर्जायाः विविधोपयोगाः प्रदर्शिताः सन्ति किमर्थं सोमदेव अनन्तरम् अग्निदेव अनन्तरं कस्य देवस्य चर्चा वर्तते इंद्रो देवस्य चर्चा वर्तते इंद्रः अंतरिक्षलोकस्य देवः पुनश्च सोमदेवः सोमदेवः किमस्ति न सृष्टेः आधार वर्तते सोमतत्त्वं रसतत्त्वं जलतत्त्वं तत् सर्वमेव तत्र सोमतत्त्वं त्रिषु लोकेषु अपि अयं विद्यमानो विद्यते वरुणः न्यायस्य देवता देवरूपेण तत्र वर्णितो वर्तते समस्त सृष्टिः नियामको अस्ति अनेन किं भवति तत्र सोमतत्त्वविषये तत्र चर्चा वर्तते सोमेन देवाः जायन्ते यत् दैवतत्त्वं वर्तते तत् सोमतत्त्वेन एव जायन्ते सोम इति नाम सोम शब्दस्य को अर्थः सोम इत्युक्ते क्रियाशक्ति सोम इत्युक्ते अन्नं सोम इत्युक्ते वीर्यं तत्र सोमस्य विषये तत्र पौराणसूक्ते सोमस्य प्रसंगे अपि तत्र सोमलता विशेषोऽपि श्रूयते सोम इति शब्दस्य अपरो अर्थः विवर्ते भवति तत्र चन्द्रमा अर्थात् तत्र सोमतत्त्व विषये अपि चर्चा भवति अनेन प्रकारेण अनन्तरं अश्विनी कुमारो अश्विनौ जुगलौ देवौ स्तः तस्य कृतेपि तत्र चर्चा वर्तते वैदिक वैद्यौ जुगल देवौ अश्विनी कुमारौ स्तः देवानां वैद्योपि कथितौ ऊर्जायाः उत्पत्तेः कृते एतौ धनात्मकं ऋणात्मक शक्ति रूपेण अपि वर्णितौ स्तः अर्थात अश्विनी कुमारौ द्वौ
इत्युक्ते एकं भवति वा धनात्मकम् अपरं च भवति वा ऋणात्मकम्। अनेन प्रकारेण तत्र वैज्ञानिकदृष्ट्यापि चर्चा वर्तते। ऊर्जायाः उत्पत्तेः कृते एतो धनात्मको ऋणात्मको इति रूपेण दृश्यते। पुनश्च यदि वयं पश्यामः तत्र मरुद्देवस्य पर्जन्यादिदेवानामपि विषये चर्चा वर्तते। सृष्ट्याः पर्जन्य अयं पर्जन्यदेवः अन्तरिक्षलोकस्य देवः पर्जन्यदेवः कथा जगत्कल्याणाय लोककल्याणाय तत्र प्रवर्तते, तस्मिन् विषये अपि चर्चा वर्तते। देवानां माध्यमे यदि ऋग्वेदे यदि वयं पश्यामः न तु केवलं तत्र देवतत्वं वर्तते अपि च राजनीतिदृष्ट्यापि तत्र विवेचनं दृश्यते। सभा समिति राजा इत्यादीनां वर्णनं तत्र सभायाः कर्तव्यं किं, समितेः कर्तव्यं किं, राज्ञः कर्तव्यं किं, राजसञ्चालनाय तत्र के नियमाः अवलम्बनीयाः, तस्मिन् विषये बहवः मन्त्राः दृश्यन्ते। आध्यात्मिकदृष्ट्या, दार्शनिकदृष्ट्या, कलात्मकदृष्ट्या, वैज्ञानिकदृष्ट्या तत्र ऋग्वेदे बहवः मन्त्राः दृश्यन्ते, येषां पदे पदे तत्र वर्णनं दृश्यते। तत्र इदानीं तत्र समाजे तत्र ये वैज्ञानिकाः ते सन्ति, ते शोधकार्यं कुर्वन्ति, तत्र किं नास्ति इति न, तत्र सर्वमेव विद्यते। तत्र इदानीन्तन केवलं तत्र आविष्कारं न केवल आविष्कारं भवति, किमपि तत्र वैज्ञानिकतत्त्वस्य अन्वेषणमेव भवति, परन्तु सृष्टिं न भवति। किमर्थं? ततो हि पूर्वमेव तत्र परमात्मना सर्वमेव साधितम्। ओन्ली वी कैन डिस्कवर, not create anything, because everything has been created by supreme. अर्थात मुख्य रूपेण ऋग्वेदस्य तत्त्वं किमस्ति न, ज्ञानतत्त्वं। ज्ञानं यदि नास्ति तर्हि किमपि नास्ति। ज्ञानं नाम विशेषरूपेण ज्ञानम्। एतदर्थं तत्र ऋग्वेदे ये मन्त्राः सन्ति ते विज्ञानसम्बन्धिताः सन्ति। विज्ञानं नाम किं नाम विज्ञानं? विशेष ज्ञानं नाम विज्ञानं। विशेष की नाम विशेषं न, विशेष इत्युक्ते अनुभूतिः। अर्थात येन ज्ञानेन अस्माकं सत्त्वप्रधानतया अस्माकं अनुभूतिर्भवति, तदेव तत्र विशेष ज्ञानं वा विज्ञानम् इति कथ्यते। तत्र ऋग्वेदे ये मन्त्राः सन्ति विशेषरूपेण अनुभूतिजन्य ज्ञान्य मन्त्राः सन्ति। तत्र अस्माकं समाजस्य कल्याणाय, देशकल्याणाय, लोककल्याणाय प्रवर्तन्ते। एतदर्थं तत्र कथामाध्यमेन भवतु, आख्यायिकामाध्यमेन भवतु, तत्र सम्पूर्णरूपेण तत्र तत्त्वं वर्तते। यदि वयं पश्यामः तत्र ऋषेः वर्णनं दृश्यते। वसिष्ठ ऋषे, अगस्त्य ऋषे। वसिष्ठ इत्युक्ते किं? वसिष्ठ इत्युक्ते जलतत्त्वं, वरुणतत्त्वं। तत्र अगस्त्य इत्युक्ते किमस्ति? अग्नितत्त्वम्। अग्निसोमात्मकं जगत्। तत्रापि मित्रावरुणौ, मित्रा इत्युक्ते सूर्य, वरुण इत्युक्ते जल। अर्थात अग्निसोमात्मकं जगत्। सोम इत्युक्ते जलतत्त्वं, सोम अग्नि इत्युक्ते सूर्य। अर्थात सम्पूर्णं जगत् वर्तते एव तत्र सोमात्मकः जगत् वर्तते, सोम रूपं वर्तते इदं जगत्। पुनश्च अग्नितत्त्वं वर्तते, आदित्यः। तत्र उभयोः मिलनेन तत्र इयं सृष्टिर्जाता। अतः परन्तु अस्य सृष्टेः कारणं, सृष्टिः कदा जाता, कथं वा जाता, कोऽपि वक्तुं न शक्यते। सृष्टि कदा जाता कोऽपि वक्तुं न शक्यते। परन्तु वयं वैदिकवाङ्मयानुसारं यदि वयं चिन्तयामः तर्हि तत्र मन्त्रेषु प्रमाणं भवति, प्रमाणं दृश्यते। तत्र किमस्ति? आदौ सलिलमेव आसीत्, आदौ असत्यमेव आसीत्, तर्हि एकात्मक होरात्मक कालः व्यतीतो भविष्यति। त्यजामः। मुख्यरूपेण ऋग्वेदस्य न तु केवलं वैज्ञानिकदृष्ट्या एव तत्र तस्य महत्त्वं वर्तते, अपि च सामाजिकदृष्ट्या तत्र यदि वयं पश्यामः ऋग्वेदेषु तत्र किमस्ति? ऋग्वेदस्य प्रायणः कतिपय सूक्तेषु संवादैः प्राचीनकर्ता वर्णिता। तेषु यमयमि संवाद, पुरुरवा उर्वशी संवाद, विश्वामित्र नदी संवाद, शर्मापणि संवाद, अक्षसूक्त इत्यादि तत्र बहूनि तत्र तत्त्वानि सन्ति। तत्र अक्षसूक्तेषु अस्माकं कृते एव शिक्षा मिलति। अक्षिर्मा दिव्य कृषिमित कृषस्व वित्ते रमस्व। पुनश्च पुरुरवा उर्वशी, तत्रापि शिक्षा मिलति। तत्र कथं अस्माकं गतिर्का स्थितिः वर्तते, मायाया तत्र अस्माकं कृते तत्र मायाः प्रभावः कीदृशो वर्तते, तत्र शिक्षा मिलति। पुनश्च शरमापणि संवादे तत्र दूतस्य कीदृशी लक्षणं भवेत्, तत्रापि अस्माकं कृते शिक्षा मिलति।
अपरं भवति एव तत्र यममि संवाद आधुनिकदृष्ट्या तत्र समाजे कथम् अस्माकं सम्बन्धो भवेत् सम्बन्धविषये तत्र चर्चा विष्यते। अनेन प्रकारेण तत्र बहुविधाः तत्र प्रतिपाद्यविषयाः वर्तन्ते। मुख्यरूपेण यदि वयं पश्यामः तर्हि वेदः भवति एव ऋग्वेदः भवति एव तद् देवतत्वम् आधारीकृत्य वर्तते। तत्रापि देवानां प्रसङ्गे अपि एकेश्वरवादः विषये अपि चर्चा भवति। एकेश्वरभावः इत्युक्ते ऋग्वेदे एकदेववादस्य सिद्धान्तः भवति। इन्द्रं मित्रं वरुणम् एकः मन्त्रः ऋग्वेदे श्रूयते। इन्द्रं मित्रं वरुणम् अग्निम् आहुरथो दिव्यस सपूर्णगरुत्मान् एकं सद् विप्रा बहुधा वदन्ति अग्निं यमं अग्निं यमं मातरिस्मान् आहुः। अर्थात एकेश्वर एव एक एव ईश्वरः सर्वत्र विद्यते। परन्तु यद्यपि वयं पश्यामः तत्रापि मन्त्रेषु अपि सर्वत्र एव कदाचित् भवन्तः पश्यन्तु यस्मिन् समये यस्य देवस्य स्तुतिर्भवति स एव देवः सर्वेषु देवेषु श्रेष्ठो भवति। अन्येपि सर्वे देवाः तस्य अधीने स्थित्वा एव कार्यं कुर्वन्ति। तत्र अत्र कथनस्य अयमेव अभिप्रायः वर्तते एक एव देवः महाभाग्यात् तथा एक एव आत्मा बहुधा स्तूयते आचार्य यास्केन तत्र निरुक्तग्रन्थे प्रतिपादितं। तथैव एक एव देवः स्वस्वकर्मानुसारं स्वस्वनियमानुसारं यथा यथा समयानुसारं स्वस्वकार्यं सम्पादयति। एक एव ईश्वरः सर्वभूतेषु गूढः रूपं रूपं प्रतिरूपो बभूव इति न्यायेन तत्र विद्यमानो वर्तते। तत्र अत्र सिद्धान्तो वर्तते एकेश्वरवादस्य। अपरं यदि वयं पश्यामः सर्वेश्वरवादः। ईश्वरः सर्वत्र विद्यते यत्र कुत्रापि पश्यतु। तत्र कथम् इत्युक्ते एक एव रुद्रानादित्यावतस्ते एकेश्वरवादस्य विषये चर्चा जाता। अपरस्मिन् मन्त्रे कथयति सहस्राणि जे रुद्राभिस्तरन्ति। रुद्रः कति न सहस्र असंख्य। तत्र असंख्य रुद्रः अर्थात जीवपुरुषः जे जीवपुरुषाः सन्ति ते देवरूपाः इति। तत्र यतोहि परमात्मा स्वयमेव एकौहं बहुश्यामपि प्रयाय इति विचिन्त्य तत्र बहुधा विभक्तम्। एतदर्थं तत्र ये जीवाः दृश्यन्ते ये जीवपुरुषाः सन्ति ते एव सर्वेश्वररूपेण तत्र ज्ञायन्ते। अनेन प्रकारेण ऋग्वेदेपि सर्वेश्वर प्रसंगे दशमण्डले सर्वेश्वरवादस्य प्रसंगो दृश्यते। यदि वयं पश्यामः तत्र ऋग्वेदस्य पुरुषसूक्ते तत्र दृश्यते किमस्ति एक एव परमात्मा बहुरूपेण बहुरूपेण तत्र दृष्टि पथे आगच्छन्ति। ईशावास्य उपनिषदि अपि प्रथममन्त्रे एव दृश्यते ईशावास्यमिदं सर्वं यत्किञ्च जगत्यां जगत्। अर्थात ईश्वरेण सृष्टम इदं जगत् किमस्ति न ईश्वर एव। अर्थात ईश्वरस्य सत्ता सर्वत्र विद्यते। तत्र सर्वेश्वरवाद विषये दशमण्डले अपि चर्चा वर्तते। त्वमग्रे वरुणो जायसे यत्त्वं त्वं मित्रो भवसि यत् समिद्धः त्वे विश्वे सहस्रपुत्रो देवः तमिन्द्रो दाशुषे मर्त्याय। अनेन स्पष्टं भवति। पुनश्च पश्यामः तत्र दार्शनिकतत्त्वदृष्ट्या यदि वयं पश्यामः तत्र ऋग्वेदे जीवब्रह्मणयोः सम्बन्धे अपि चर्चा वर्तते। अर्थात ऋग्वेदे पुरुषसूक्तो भवतु वाक्सूक्तो भवतु नासदीयसूक्तो भवतु वा अस्य वामयसूक्तो भवतु तत्र सुन्दररूपेण तत्र चर्चा वर्तते। दार्शनिकदृष्ट्यापि ऋग्वेदस्य तत्र चर्चा श्रूयते। तत्रापि जीव परम संबंधे एकः मन्त्रः दृश्यते। तत्र द्वा सुपर्णा सौजा सखाया समान वृक्षं परिशस्वजाते तयोरन्यः पिपलस्वादुतेन स्नन् नन्यो अभिचा कसेति। द्वा सुपर्णा सौजा सखाया समान वृक्षं परिशस्वजाते। अर्थात सृष्टि किमस्ति तत्र इयं सृष्टिः सृष्टौ जगत् किमस्ति तत्र वृक्षरूपः अस्ति। जीवात्मा परमात्मा दो पक्षिणो तत्र एकः किं करोति एका पक्षी किं करोति तत्र सुख दुःख रूपं तत्र फलं भुनक्ति अपरं च केवल द्रष्टा पुरुष रूपेण तिष्ठति। अनेन प्रकारेण तत्र जीव परम संबंधे अपि चर्चा वर्तते। सृष्टि उत्पत्ति प्रसंगे अपि तत्र ऋग्वेदे दृश्यते। यथा तत्र किमस्ति न सृष्टि उत्पत्ति प्रसंगे पुरुष सूक्तं श्रूयते।
ऋग्वेदे अपरं च किं तत्र दशममण्डल अन्तिमभागे तत्र तस्मात् यज्ञात् सर्वहुतरेतः सामानि जग्ने छन्दागुंसि जग्ने तस्मात् द्वितीय तस्मात् जात सन्ध्यायां तत्र वयम् उच्चारणं कुर्मः। तत्र कथम् इत्युक्ते ऋतं च सत्यं च भिद्धा तपसु ददायत तत्रात्र जायत ततः समुद्रो अन्नवः समुद्रात् अन्नवात् अधिसंवत्सरो जायत अहोरात्राणि विदधद्विपसे। अनेन प्रकारेण तत्र दृश्यते। पुनश्च पुरुषस्तेऽपि विराट पुरुषः यं सृष्टेः मूलकारणमपि वर्तते। मनसा ज्ञात संपूर्ण चतुर्णां वेदानां तत्र चतुर्णां वर्णानाम् उत्पत्तिर्जाता इति श्रूयते। चतुर्वर्णानां तत्र प्रसंगेपि तत्र ऋग्वेदे दृश्यते। यथा किमस्ति ब्राह्मणस्य मुखमासीत् बाहुराजन्यः कृतः औरोतदिशद्विषः पदव्यागुं शूद्रो अजायत। अर्थात चतुर्वर्णानाम् उत्पत्ति विषय प्रसंगेपि तत्र दृश्यते। पुरुष नासदीय सूक्त हिरण्यगर्भ सूक्तेपि तत्र सृष्टि उत्पत्ति प्रसंगेपि चर्चा वर्तते। अनेन प्रकारेण तत्र तत्र ऋग्वेदस्य प्रतिपाद्य विषयाः वर्तन्ते। सामाजिक दृष्ट्या राजनीतिक दृष्ट्या तत्र आर्थिक दृष्ट्या वैज्ञानिक दृष्ट्या तत्र ऋग्वेदस्य महत्वपूर्णं स्थानं विद्यते। एते सन्ति मुख्यरूपेण ऋग्वेदस्य प्रतिपाद्य विषयाः। यदि वयं पश्यामः यजुर्वेद सम्बन्धे तर्हि को यजुर्वेद यजुर्वेदस्य का संज्ञा वर्तते। यज्ञोपरियुक्तेयं वेदः यज्ञ सम्पादनार्थमेव आविर्भूतः। यज्ञ सम्पादनं नाम ब्रह्म सम्पादनं। एषो वै प्रत्यक्षं यज्ञः यत् प्रजापति इति सप्तब्राह्मणे श्रूयते। अर्थात् विष्णुदेवः यज्ञपुरुषः स एव तत्र सर्वत्र विद्यमानः इति। विष्णुर्वै यज्ञः यज्ञो वै विष्णुः। यथा विष्णुः सत्ता सर्वत्र विद्यते सर्वत्र एव विष्णुः सत्ता विद्यमान भवति तथैव यज्ञस्य सत्ता अपि सर्वत्र विद्यमान। पुनश्च कोऽयं यजुर्वेद अर्थनामकरीति तत्र किं करोति तत्र यत् पाठं करोति वा अध्ययनं करोति सम्पादयति सर्वमेव यजुर्वेदः। यज्ञोपरोक्तं यजः यजुर्वेदः। यजुर्वेदस्य किमर्थं प्राधान्यं वर्तते एतदस्मिन् प्रसंगे यजुर्वेदस्य प्रथम मंत्रे एव यजुर्वेदस्य प्रशंसा श्रूयते। ईशेतोर्यत्वा वायवस्था देवो वस्सविता प्रार्पयतु श्रेष्ठतमाय कर्मणे। अर्थात श्रेष्ठतमाय कर्मणे यज्ञो वै श्रेष्ठतमं कर्म इति शतपथब्राह्मण वचनात् वैदिक साहित्ये यज्ञस्य महत्वपूर्णं स्थानं विद्यते। वायुपुराणे अपि उक्तं वर्तते यजुर्वेदः यजुः शब्द उत्पद्यते। यजुर्वेद यजुः यजुः यत् जुहुः यजुः यत् जुहुः। यत् धातु शब्दस्य अर्थः भवति गतिमान्। जुहुः शब्दस्य अर्थः भवति आकाशः वायुः गतिमान्। जुहुः आकाशः स्थिरः वा स्थितिशीलतत्त्वम्। अर्थात् तत्र किम् अस्ति एकं भवति एव गतिशीलम् अपरं च एव स्थिरम्। अनेन प्रकारेण यदि वयं तत्र वैज्ञानिकदृष्ट्या यदि वयं चिन्तयामः एकं स्थिरं भवति अर्थात् न्यूट्रन् अपरं भवति एव प्रोटॉन चलन शक्ति भवति अर्थात न्यूट्रॉन प्रोटॉन। जुहु नाम प्रोटॉन यत् नाम इलेक्ट्रॉन। इलेक्ट्रॉन प्रोटॉन उनयोः मध्ये तत्र संबंधो भवति। तत्र यज्ञः सम्पाद्यते अर्थात यजुर्वेदेन तत्र सृष्टि सम्पादनं भवति। एतदर्थं यत् जुहि इति नामकरणस्य विशेषः वर्तते। यज्ञेषु क्रिया विशेष सम्पादनाय तत्र देवता विशेष संबंधम उच्चारण मंत्राणाम उच्चारण कृत्वा अध्वर्यु नामक ऋत्विकी यज्ञ संपादनम करोति। निरुक्तस्य वचनानुसारं यत् यजु शब्दस्य को अर्थः यजुर्यजते अर्थात यजुर्यजते अर्थात यज्ञ संबंधित मंत्राः यत्र सन्ति ते यजुः। पुनश्च मीमांसानुसारं यजुर्वेदस्य का संज्ञा वर्तते अन्यताक्षरावसानो यजुः। अर्थात जत्र अक्षराणां संख्या नियतं नास्ति अन्यता। यथा हिरण्यगर्भ इत्येषः मंत्रः क्षुद्र मंत्र वर्तते परंतु आ ब्रह्मन् ब्राह्मणो ब्रह्मवर्चसि जायता महाराष्ट्रे राजन्यः चोर इखव्योति व्याधि महारथे जायतान्दोग्धि धेनुर्गोढा नड्वानासुः सप्तिः पुर बृहत्तं वर्तते। अर्थात अत्र अक्षराणां संख्या नियतं नास्ति। हिरण्यगर्भ इत्येषः अपरं पश्यतु आ ब्रह्मन्
अनेन प्रकारेण यदि पश्यामः तर्हि अन्यताक्षरावसानो यजुः अर्थात गद्यात्मको यजुः गजुः यजुः भवत्येव गद्यात्मको यजुः अर्थात गद्यात्मको मन्त्रः यजुः इति संज्ञा यजुः इति शब्देन ज्ञायन्ते अर्थात यजुर्वेदस्य शाखा अपि कति शाखाः सन्ति तत्र यजुर्वेदस्य शाखा एकशतं शाखाः सन्ति तत्र एकशतं शाखा कथम् इत्युक्ते तत्र अस्माकं शरीरस्य संरचना मेरु 101 संख्यकैः तत्र अस्थिभिः एव तत्र जायते एतदर्थं तत्र यजुर्वेदः तत्र 100 शाखा यजुर्वेदस्य 100 शाखा विद्यन्ते अथर्वे ऋग्वेदस्य 21 शाखा किमर्थम् इत्युक्ते अस्माकं शरीरस्य संरचना 21 तत्त्वैः एव तत्र तत्त्वभिः तत्र संज्ञायते तथा पंच ज्ञानेन्द्रियाणि पंच कर्मेन्द्रियाणि पंच विषय पंच तन्मात्रा अहंकार आहत्य 21 तत्त्वानि सन्ति एतदर्थं ऋग्वेदस्य शाखा अपि 21 वर्तन्ते 21 अनन्तरं वयं पश्यामः तत्र यजुर्वेदस्य तत्र विभाजनं द्विधा विभज्यते शुक्लयजुर्वेद कृष्णयजुर्वेद अनन्तरभेदेन तत्र द्विधा विभज्यते शुक्लयजुर्वेदस्य तत्र आदित्य संप्रदाय शुक्लयजुर्वेदस्य प्रतिनिधित्वं करोति कृष्णयजुर्वेदस्य प्रतिनिधित्वं करोति ब्रह्म संप्रदायः अत्र केवलं शुक्लयजुर्वेदस्य नामकरणस्य किम् अस्ति सार्थकता इत्युक्ते शुक्लयजुर्वेदे केवलं विनियोगरहित केवलं मन्त्राः दृश्यन्ते परन्तु कृष्णयजुर्वेदे विनियोग सहित मंत्राः दृश्यन्ते हला अनेन प्रकारेण तत्र यजुर्वेदस्य शुक्लयजुर्वेदस्य कृष्णयजुर्वेदस्य विषये चर्चा दृश्यते शुक्लयजुर्वेदस्य माध्यन्दिनी शाखा काणो शाखा इति द्वे शाखे इदानीं प्राप्येते प्रथमा माध्यन्दिनी शाखायाः प्रचार प्रसारः उत्तर प्रदेशे वा उत्तर भारते अधिकतया दृश्यते द्वितीया च काणो शाखायाः तत्र प्रचार प्रसारः तत्र महाराष्ट्रे उत्कल प्रदेशे च प्राप्यते अनयोः तत्र शाखयोः सहिते विभिन्न भिन्ने सत्यावपि स्वल्पमेव तत्र भेदं धारयतः बहुषु अंशेषु समानता अपि विद्यते माध्यन्दिनी शाखा काणो शाखा अनयोर्मध्ये प्रायतः समानता दृश्यते इदानीं कृष्णयजुर्वेद विषये यदि चिन्तयामः तर्हि तैत्तिरीय शाखा अस्याः कृष्णयजुर्वेदस्य महत्वपूर्णा शाखा अस्ति अस्यां किमस्ति सप्तकाण्डानि सन्ति चतुर्चत्वारः प्रपाठकाः सन्ति अनेन प्रकारेण अस्य आचार्य सायणस्य शाखा अस्ति अर्थात इयं शाखा आचार्य सायणस्य वर्तते एतदर्थम् आचार्य सायणेन भाष्यम् आदौ अस्य शाखायाः कृतम् अनन्तरम् अस्याः तत्र तैत्तिरीय शाखायाः तत्र ब्राह्मणानि श्रौतसूत्राणि गुह्यसूत्राणि इदानीं यावत् अक्षुण्णाः अपि सन्ति अपरम् अस्ति मैत्रायणी संहिता तत्रापि कठसंहिता कपिष्ठसंहिता इदानीं चतस्रः शाखाः दृश्यन्ते यद्यपि षडशीतिः शाखाः तत्र कृष्णयजुर्वेदस्य वर्तन्ते परन्तु इदानीम् अन्याः शाखाः सर्वाः लुप्ताः केवलं चतस्रः शाखाः इदानीं दृश्यन्ते यजुर्वेदस्य शुक्लयजुर्वेदस्य यदि वयं पश्यामः तर्हि शुक्लयजुर्वेदस्य के सन्ति प्रतिपाद्यविषयाः तत्र शुक्लयजुर्वेदस्य प्रमुखविषयो वर्तते किं कर्मकाण्ड अर्थात कर्मकाण्डेन सह न तु केवलं कर्मकाण्डम् एव तत्र शुक्लयजुर्वेदस्य प्रतिपाद्यविषयो वर्तते दार्शनिकविषयाः अपि अत्र वर्णिताः सन्ति राष्ट्रस्य कृते अपि विवरणं वर्तते तत्र अहं राष्ट्र किमस्ति राष्ट्रं मे दत्त बहवः मन्त्राः तत्र सन्ति राष्ट्रसम्बन्धितमन्त्राः अर्थशास्त्रस्य कौटिल्य अर्थशास्त्रस्य कृते अपि तत्र यजुर्वेदस्य बहवः मन्त्राः अपि दृश्यन्ते देहि मे ददामि नीते देहि नीते ददौ निहारं निहारामि ते निहारं निहारासि मे स्वाहा अत्रापि तत्र अर्थशास्त्रस्य आदान प्रदानस्य विषये तत्र श्रूयते शूल्यसूत्राणां यत् बीजं तत्त्वं वर्तते तत्र अवलोकनं यदि वयं कुर्मः चेत् तर्हि तत्र किमस्ति तत्र शुक्लयजुर्वेदे वर्तते चित्तनिर्माण प्रसंगे 800 धिको 10,000 संख्यकाभिः इष्टकाभिः चित्तनिर्माणं भवति सुपर्णचित्ति भवतु सेनचित्ति भवतु क्षुद्रचित्ति भवतु तत् चित्तनिर्माण प्रसंगे यदि पश्यामः तत्र कथं तत्र वेदि चित्तनिर्माणं भवति
तत्र शूलसूत्रस्य दृष्ट्या यदि वयं पश्यामः तर्हि तत्र महत्वपूर्णं स्थानं विद्यते। ज्ञान कर्म उपासना भेदेन यदि वयं पश्यामः तत्र यजुर्वेदस्य स्थानं भवत्येव कर्म प्रधानं। कर्म प्रधानत्वात् यजुर्वेदस्य स्थानं महत्वपूर्णं वर्तते। यज्ञो वै श्रेष्ठतम कर्म। एतदर्थं तत्र यतो हि यज्ञकर्मणि एव यज्ञ संपादनेन एव विश्वस्य पालनं भवति। अग्निहोत्रेण अस्य विश्वस्य पालनं भवति। दशपूर्णमासाभ्याम् अस्य जगतः सृष्टिर्भवति। दशपूर्णमासेन स्वर्गकामो यजेत इति तत्र श्रुतिवचनमपि श्रूयते। पुनश्च तत्र शुक्लयजुर्वेदस्य प्रधान तत्त्वं किमस्ति यदि वयं पश्यामः तर्हि ज्ञान कर्म समुच्चय भावः। पश्यतु प्राणो भवति इषयत्वर्यत्वा वायवस्था देवो वश्यविता प्रार्पयतु श्रेष्ठतमाय कर्मणे। अर्थात श्रेष्ठतम कर्म कर्म चतुर्विधम्। अकर्म कर्म अप्रशस्त कर्म प्रशस्त कर्म श्रेष्ठ कर्म श्रेष्ठतम कर्म। श्रेष्ठतम कर्म किम् इत्युक्ते यज्ञ वै श्रेष्ठतमाय कर्मणे। यज्ञ वै श्रेष्ठतम कर्म किमर्थम् इत्युक्ते यज्ञो यत् किमपि दीयते तत् आदित्यलोकं गच्छति। आदित्यात् वृष्टिः जायते, वृष्टे अन्नं भवति। एतदर्थं कथ्यते यज्ञो वै श्रेष्ठतम कर्म। अर्थात् यज्ञो वै श्रेष्ठतम कर्म शतपथ ब्राह्मणेऽपि श्रूयते, शुक्लयजुर्वेदेऽपि श्रूयते। अर्थात् कर्मं कुरु कर्मं कुरुति प्रथम अध्यायात् आरभ्य इसे तोर्यत्वा इति आरभ्य अन्तिमं प्राणाय स्वायत्तम् अर्थात् उन्नत 40 अध्यायं यावत् संपूर्णं संहितायां सर्वत्र एव कर्मणः प्राधान्यं वर्तते। कर्मं विना किमपि नास्ति, गतिर्नास्ति। अकर्मादस्यु एतदर्थं ऋग्वेदे श्रूयते अकर्मादस्यु। जः कर्मं न करोति सः दस्यु अर्थात् चोर अर्थात् दस्यु स्वरूपः वर्तते। एतदर्थं तत्र यजुर्वेदः किम् उपदिशति, किं न कर्मं कुरु यत् कर्मणा क्रियते तत् वाचा आगच्छति। वाचा एव तत्र सर्वं सम्भवति। एतदर्थं कर्मणः शुद्धिः यदि भवति चेत् तत् कर्मशुद्धिः यदि भवति चेत् तर्हि आत्मशुद्धिः भवति। आत्मशुद्धिः भवति चेत् तत्र मनःशुद्धिः भवति। मनसः कारणं भवति, मनसः तत्त्वं वर्तते, मनसः स्थिरीकरण उपायः सर्वत्र विद्यते। एतदर्थं तन्मे मनः शिवसङ्कल्पमस्तु। अर्थात् मनसः स्थिरीकरणं तत्र मुख्य उद्देश्यमस्ति। यजुर्वेदस्य मुख्य उद्देश्यमस्ति मनसः स्थिरीकरणं। यत्र मनसि दुर्बलता आगच्छति, यत्र मनसि संकीर्णता आगच्छति तत्र एव बाधाः जायन्ते, तत्र एव दुर्बलताः जायन्ते, तत्र एव सर्वाणि कार्याणि अपूर्णतां भवति। एतदर्थं महाभारतयुद्धस्य अयमेव कारणं वर्तते। तत्र कर्मपरायणाः पाण्डुपुत्राः आसन्, अकर्मणाः ये सन्ति ते कौरवाः आसन्। तत्रापि इयं तत्र यदि वयं परिपाटी पश्यामः चेत् तर्हि तत्र कर्मणः तत्र यत्र हानिर्भवति तत्र तु बाधा एव आगच्छति। एतदर्थं तत्र मुख्यरूपेण कर्म प्रसंगो एव तत्र यजुर्वेदस्य मुख्य प्रतिपाद्य विषयः वर्तते। पश्यतु अन्तिम मंत्रः किमस्ति? कर्मं कुरु इति उक्त्वा अन्तितो गत्वा कथयति न कर्मणा मुक्तिः नास्ति, ज्ञानमपि अपेक्षते। ज्ञान कर्म समुच्चयो भावविदे विद्याञ्च विद्यान्त जत्तद्वेदोभयगुं सह अविद्या मृत्युं तीर्त्वा विद्ययामृतमश्नुते। अर्थात विद्यया साकम् अविद्ययाः अपि आवश्यको वर्तते, कर्मणा साकं ज्ञानस्य अपि आवश्यकता अस्ति। विद्याञ्च विद्याञ्च जत्तद्वेदोभयगुं सह अविद्यया मृत्युं तीर्त्वा विद्ययामृतमश्नुते न स्पष्टं भवति। अर्थात तत्र अन्ततो गत्वा ईशावास्य उपनिषदि कथयति न कर्मणा मुक्तिर्नास्ति, अंधं तम प्रविशन्ति जो विद्याम् उपासते। जे अविद्याम् उपासते, जे अविद्यायाः उपासनं कुर्वन्ति ते अंधं तम अर्थात नरकं प्रति गच्छन्ति। पुनश्च कथयति इतोपि अधिकं गच्छन्ति जे विद्यायाः उपासनं कुर्वन्ति। ततो भूय इबते तमो यौ विद्यया गौरताः। अर्थात विद्यायाः उपासनं जो कुर्वन्ति तेपि अधिकं तत्र नरकं गच्छन्ति। एतदर्थं तत्र कथयति तत्र विद्याञ्च अविद्याञ्च विद्यायाः आवश्यकता अस्ति, अविद्यायाः अपि आवश्यकता अस्ति। अन्ततो गत्या कथं वयम् उत्तमपथे चलामः तस्मिन् प्रसंगे तत्र जीवपुरुषः प्रार्थयति अग्नेन सुपथाराय अस्मान् विश्वानि देव भयुनानि विद्वान्
यो यो यजमजो हुराणमे न भूयिष्ठान् ते नम उक्तिं विधेम। अग्ने नय सुपथा राये अस्मान् विश्वानि देव वयुनानि विद्वान्। प्रारंभतः तत्र यज्ञ कर्म प्रारंभे किं कथयति? जीव पुरुषः पार्थयति, हे अग्नि, अग्ने व्रतपते, अग्ने व्रतपते व्रतञ्च हरिष्यामि तच्छोकेयं तन्मे राध्यताम् इदमहमन्रोता सत्यमुपैमि। हे अग्नि, अग्नि व्रतपति अग्नि, इदम अहम अनृतात् सत्यमुपैमि, असत्य भाषणात् सत्य भाषणं कर्तुं गच्छामि, देवं त्वं प्राप्तुम् इच्छामि। अनेन प्रकारेण तत्र आदौ संकल्पं नयति। संकल्पं नाम मनसः स्थिरीकरणार्थम् एव तत्र कि प्रतिज्ञां नयति। अन्ततः गत्वा पुनः अग्निमेव संस्थाप्य अग्निमेव प्रार्थयति, हे अग्निदेव अग्ने नय सुपथा राय अस्मान् विश्वा। हे अग्नि, अहम तत्व निर्बोध अस्मि, अहम किमपि न जानामि, त्वं मां सुपथा उत्तम पथि तम आनयतु नयतु। तत्र कथनस्य अयमेव अभिप्राय वर्तते, परमात्मा एव सर्वं करोति, सर्वं साधयति, एष एव साधु कर्मं कारयति। जो जीव पुरुषा ऊर्ध्वं निनिशते एष एव असाधु कर्मं कारयति, जो जीव पुरुषम अधो निनिशते। अर्थात मुख्य कारण वर्तते तत्र किं? तत्र परमात्मा एव। तत्र यदि वयं पश्यामः, संपूर्णं जगत सम्यक रूपेण तत्र सुखेन तिष्ठतु, सर्वे जीवाः अपि तत्र सुखेन निवसन्तु। एतस्मिन् प्रसंगे तत्र आ ब्रह्मन् ब्राह्मणो ब्रह्मवर्चसि जायता अस्य मन्त्रस्य एव तत्र अनुशीलनं कुर्वन्तु। पर्जन्यो वर्षतु, फलवत्यः भवन्तु ओषधयः। अर्थात सर्वेपि ये जीवपुरुषाः भवन्ति, ये जन्तवः सन्ति, ते सुखेन तिष्ठन्तु इति तत्र वैदिक प्रार्थना वर्तन्ते। ईश्वरस्य कृते प्रार्थना, विश्वस्य कृते प्रार्थना, जत्र विश्वं भवति एकनीडं हला। अनेन प्रकारेण तत्र यजुर्वेदस्य तत्र विषयो वर्तते। पश्यामः, यजुर्वेदस्य 44 अध्यायेषु प्रथमोऽध्यायः वर्तते। तत्र 44 अध्यायाः सन्ति। प्रथम द्वितीय 2 अध्यायौ दशपूर्णमासेष्टि संबंध मंत्राणां तत्र संग्रहो वर्तते। तृतीय अध्याय अग्निहोत्राय अग्निहोत्र जागस्य वर्णनं वर्तते। चातुर्मासस्य मंत्राणामपि संग्रहो वर्तते। चातुर्मासे तत्र कथं चातुर्मासस्य चातुर्मासे कर्मणि भवति, अग्निहोत्रस्य संबंध कथम् एव सायं प्रातः काले भवति। दशपूर्णमासाभ्यां तत्र स्वर्गकामे तत्र दशपूर्णमास यागस्य संबंध कथं पक्षेण साकं भवति। जतो हि संधि समये एव तत्र रोगाः जायन्ते, संधि समये एव तत्र विचाराः आगच्छन्ति, तत्र जे प्रदूषितः विचाराः आगच्छन्ति। तदर्थमेव जीव पुरुषः तस्मिन् समये यदि परमात्मनः ध्यानं कुर्यात् तर्हि तत्र तस्य मनः न्यूनमेव तत्र किं शिवसंकल्पं वा स्थिरं भविष्यति वा शिवसंकल्पं भविष्यति इति विचिन्त्य एव तत्र जागाः तत्र संधिकाले एव प्रवर्तन्ते। अनेन प्रकारेण तत्र अष्टम अध्याय चतुर्थ अध्यायत अष्टम अध्यायं यावत् सोमजागानां चर्चा वर्तते। नवम अध्याये तत्र वाजपेयस्य, दशम अध्याये राजस्वस्य, एकादश अध्यायत आरभ्य अष्टादश अध्यायं यावत् अग्निचयन जागस्य चित्तनिर्माण जागस्य वर्णनं दृश्यते। तत्रापि षोडश अध्याये शतरुद्र होमं वर्णनं दृश्यते। तत्र रुद्रेः महत्त्वं कथं नमस्ते रुद्रमन्यवैतः आरभ्य 67 मंत्राः तत्र काणसंहितायां दृश्यन्ते। तत्र पुनश्च किं सप्तदश अध्याये तत्र वसुधार होमक मंत्राः तत्रापि दृश्यन्ते। अनेन प्रकारेण 22 अध्याय अष्टादश अध्यायतः 19 अध्यायतः 21 अध्यायं यावत् सौत्रामणि जागस्य प्रसंगे चर्चा वर्तते। कथम इत्युक्ते सौत्रामण्यां सुरां पिबेत। सुरा जाग, सुरा निर्माण विधि, कथम सुरा निर्माणं कर्तव्यं तस्मिन् प्रसंगे चर्चा वर्तते। सौत्रामण्यां सुरां पिबेत। सुरां तत्र सौत्रामण्यां किं न सौत्रामण्यां मलिनत्वं जायते। मलिनत्वं तत्र मानवः, यत्र शुद्धत्वं तत्र देवाः। मलिनत्वं किमर्थं? जतो हि मानवः अनृतं वदन्ति, जतो हि मानवः तत्र क्षीणशक्तयः भवन्ति। एते जीवपुरुषाः तत्र म्रियमाणाः कदाचित् एव तु अमृतत्वं न प्राप्नुवन्ति। किमर्थं? जतो हि असतभाषणं कुर्वन्ति। अतः मलिनत्वं जायन्ते।
तत्र एतदर्थं सुरायाः आवश्यकता अस्ति। संसारे देवतत्त्वस्य अपि आवश्यकता अस्ति, मलिनतत्त्वस्य अपि आवश्यकता अस्ति। एतदर्थं तत्र सौत्रामणिजागस्य विषये चर्चा वर्तते। अपरं च तत्र यदि पश्यामः अनन्तरं किमस्ति, दश अश्वमेधयागस्य अर्थात् 22 अध्यायात् आरभ्य 25 अध्यायं यावत् दश अश्वमेधयागस्य चर्चा वर्तते। अत्र अश्वमेध मेध इत्युक्ते तत्र तु केवलमेव मेध शब्दस्य यदि चर्चा वयं कुर्मः तर्हि कालो अधिको भविष्यति। तर्हि अत्र अश्वमेध प्रसंगे अपि यदि वयं पश्यामः, किमर्थम् अश्वमेधस्य, यतोहि राम जः ब्रह्महत्यां करोति तस्य कृते एव तत्र अश्वमेध यागस्य एव तत्र वर्णनं भवति। एतदर्थं तत्र अश्वमेध याग विषये प्रसङ्गः आगच्छति। अनन्तरं पश्यामः तर्हि षड्विंशतितः 29 अध्यायं यावत् तत्र खीलमन्त्राणां संग्रहो वर्तते। 30 अध्याये चतुरशीत्यधिक शतसंख्यकानां तत्र मंत्राणां दृश्यते। तत्र पुरुषमेधयागस्य वर्णनं दृश्यते। 31 अध्याये तत्र पुरुषसूक्तस्य चर्चा वर्तते। अनन्तरं 32 अध्याये सर्वमेधस्य, 33 अध्याये उभयो अध्याये तत्र वर्तते। अनन्तरं 35 अध्याये पितृमेधयज्ञ संबंधित मंत्राः दृश्यन्ते। 37 अध्यायात् आरभ्य 39 अध्यायं यावत् प्रवर्गयागस्य वर्णनं दृश्यते। प्रवर्गयागस्य वा प्रवर्गमन्त्राणां विशदवर्णनं तत्र वर्तते। 40 अध्यायः ईशावास्योपनिषत् इति कथ्यते। अस्मिन् अध्याये दार्शनिकतत्त्वानां तत्र गहन विवेचनं वर्तते। अर्थात् तेन त्यक्तेन भुञ्जिता मा गृधकस्य सिधनम्, अर्थात् त्यागपूर्वकमेव तत्र भोगः कर्तव्यः, परन्तु तेन त्यक्तेन भुञ्जिता मा गृधकस्य सिधनम्, कस्यचित् धनं न स्वीकृत्य एव त्यागपूर्वक एव जगतः तत्र भोगः कर्तव्येति तत्र चर्चा वर्तते, आदेशोऽपि वर्तते। अत्र ईश्वर ईशावास्य उत्तर मन्त्रेण अपि तत् स्पष्टं भवति। ईश्वर एक एव अस्ति, तत्र सर्वत्र एव तस्य सत्ता विद्यते। अनेन प्रकारेण यदि वयं पश्यामः तर्हि ऋग्वेदस्य यजुर्वेदस्य महत्वपूर्णं स्थानं विद्यते। ईशावास्य उपनिषदः अपि स्थानं महत्वपरिवर्तते। अस्य प्रचार प्रसार इदानीं यजुर्वेदस्य एव सर्वत्र अधिकतया दृश्यते। इदानीं पश्यामः सामवेद संहिता विद्यते। सामवेदे किम् अस्ति, उपासनायाः तत्र महत्वं वर्तते। उपासनायाः महत्वं तत्र प्रतिपादितं वर्तते। ईश्वर प्राप्तेः सर्वाधिक महत्वं उपासनायाः वर्तते। जीवपुरुषः किम् अस्ति, जीवनस्य परमं चरमं लक्ष्यं किम् अस्ति, मोक्षप्राप्तिः। मोक्षप्राप्त्यर्थमेव तत्र जीवपुरुषः सर्वत्र प्रयतते। तर्हि मोक्षप्राप्तिः कथं भविष्यति, उपासनाया। यद्यपि ईश्वर प्रणिधानाद् वा इति सूत्रं वर्तते, परन्तु तत्र अष्टांगयोग साधनं भविष्यति वा अष्टांगयोग माध्यमेन अपि तत्र निर्वाणं भवितुं शक्यते। पुनश्च चित्तवृत्ति निरोध माध्यमेन अपि निर्वाणं प्राप्तुं शक्यते। परन्तु उपासनायाः तत्र महत्त्वं किमर्थम् इत्युक्ते तत्र किम् अर्चा पूजनं वा ईश्वर प्रणिधानं, तत्र उपासनायाः महत्त्वं, तत्र तदर्थमेव उपासनायाः महत्त्वं। सामवेदस्य मुख्य प्रतिपाद्य विषय वर्तते उपासना। भगवता एतदर्थम् उक्तं वेदानां सामवेदस्मि। अत्र वैदिक संहिता भागेषु तत्र सामवेदस्य महत्त्वं वर्तते। साम शब्दस्य को अर्थः, साम शब्दस्य यदि अर्थं वयं पश्यामः चेत् साम शब्दस्य अर्थः भवति गानं। गानम् अतएव उक्तमस्ति गीतिषु सामाख्या, तत्र जैमिनीय न्यायमालायां जैमिनिना प्रोक्तं गीतिषु सामाख्या, अर्थात् यस्मिन् वेदे विशिष्ट गान पद्धत्या मंत्राणां ज्ञानं भवति तस्य नाम साम इति संज्ञा भवति। अर्थात् बृहदारण्यकोपनिषदि अपि कथ्यते तत्र स च अमस्येति तत् साम्नः सामत्वं। सा शब्दस्य अर्थः भवति रुक्, अम शब्दस्य अर्थः भवति स्वर। अर्थात ऋग्वेद मंत्र के ऊपर जब स्वर होता है तो उसको कहते हैं सामवेद, साम मंत्र। अर्थात जत्र रुचामुपरि गानं भवति स एव सामः। पुनः सा अम, सा अर्थात वाक्, अम अर्थात प्राण, अर्थात प्राण शक्ति, अर्थात यस्मिन् वेदे वाक् तत्त्वस्य प्राण तत्त्वस्य समन्वय वर्तते स एव साम। सामवेदस्य दो भागो स्तः,
एकः भवति पूर्वार्चिकः अपरः भवति पुत्रार्चिकः। पूर्वार्चिके 6 प्रपाठकाः सन्ति, उत्तरार्चिके तत्र 9 प्रपाठकाः सन्ति। अनेन प्रकारेण तत्र पूर्वार्चिक त्रिधा विभज्यते। तत्र छन्द छन्दसि छन्दसिका इति भेदेन विषयानुसारं यदि वयं पश्यामः तर्हि पूर्वार्चिके तत्र गानं भवति, आग्नेय पर्व, ऐन्द्र पर्व, पवमान पर्व, आरण्यक पर्व। अनेन प्रकारेण तत्र चतुर्षु भागेषु तत्र विभक्तो दृश्यते सामवेदः। तत्र उत्तरार्चिके अपि तत्र किं भवति, उत्तरार्चिके केवलं प्रपाठकाः 9 प्रपाठकाः सन्ति खलु। तत्र 25,000 मन्त्राः सन्ति। तत्र मुख्यरूपेण उत्तरार्चिके गानस्य प्राधान्यं दृश्यते। दशरात्रं, संवत्सरम्, अहीनं, सत्रं, प्रायश्चित्तम् इत्यादि तत्र विषयाः तत्र दृश्यन्ते। अनेन प्रकारेण यदि वयं पश्यामः सामवेदस्य शाखाः कति, इदानीं तु न दृश्यन्ते सहस्रशाखाः, परन्तु सहस्ररत्न सामवेदः इति तत्र पतञ्जलिना महाभाष्ये उक्तं। सहस्ररत्न सामवेदः शिष्याणां प्रमादेन भवतु वा अनध्याय दिवसे वा अनध्याय कारणात् भवतु। इदानीं तत्र वा केचन कथयन्ति इन्द्रस्य वज्रप्रहारेण सहस्रशाखाः विनिष्टा इति, केचन कथयन्ति, चाणक्योकारः अपि तत्र कथयति। अनेन प्रकारेण यदि वयं पश्यामः, परन्तु इदानीमेव तत् केवलमेव सामवेदस्य तिस्रः शाखाः एव तत्र दृश्यन्ते। राणायनीय, कौथुमीय, राणायनीय, जैमिनीय इति भेदेन तत्र कौथुमीय, राणायनीय, जैमिनीय इति भेदेन तत्र तिस्रः शाखा एव दृश्यन्ते। कौथुम शाखायाः तत्र इदानीं प्रचार प्रसारः अधिकतया दृश्यते। अस्य शाखा ताण्ड्य ब्राह्मणस्य सम्बन्धः वर्तते। अस्य शाखायाः साकं तत्र आचार्य शङ्करेणापि अस्य कौथुम शाखायाः उपरि भाष्यं कृतं। अनेन प्रकारेण यदि वयं पश्यामः राणायनीय शाखा तत्र कौथुमीय शाखावत् एव समाना एव वर्तते। किञ्चित् भिन्नत्वं वर्तते, किञ्चित् भिन्नत्वम् अस्ति, परन्तु केवलं किम् अस्ति भिन्नत्वम् इत्युक्ते तत्र उच्चारणगत भिन्नत्वं वर्तते, उच्चारणगत पार्थक्यं दृश्यते। कौथुमीय जनाः किं कथयन्ति, हाउड, हाड, हाय। कौथुमीय जनाः हाड, राय, एद्या इंद्रते सातन सातंभूमि ऋता ओवा अवा इति उच्चारयन्ति। परन्तु राणायणीयाः ये सन्ति तेन हावु हाव् राय् अनेन प्रकारेण उच्चारणं कुर्वन्ति। अस्याः तत्र किमस्ति, भिन्नता दृश्यते। जैमिनीय शाखायाः तत्र यदि प्रसंगे वयं चिन्तयामः तर्हि कौथुम शाखायोः मध्ये तत्र किञ्चिदेव भिन्नं दृश्यते। जैमिनी शाखायाः तत्र पाठभेदोऽपि वर्तते, मन्त्रेषु अपि तत्र भिन्नता अपि दृश्यते। इदानीं कौथुम जैमिनीय शाखायाः प्रचार प्रसारः केवलं कर्णाटक प्रदेशे एव प्रायतः दृश्यते, अन्यत्र कुत्रापि न दृश्यते। परन्तु जैमिनीय शाखा प्रचार प्रसारः इदानीम् अधिक बहुलतया कुत्रापि न दृश्यते। कौथुम शाखायाः प्रचार प्रसारः एव दृश्यते। अत्र अष्टौ जे ब्राह्मण ग्रन्थाः सन्ति, मुख्यतः प्रमुखरूपेण जे अष्टसङ्ख्यकाः ब्राह्मण ग्रन्थाः दृश्यन्ते, तेषां ब्राह्मण ग्रन्थानां सम्बन्धः प्रायतः कौथुम शाखया साकं विद्यते। जैमिनीय शाखया साकं केवल जैमिनीय ब्राह्मणस्य सम्बन्धः वर्तते। अन्यस्य ताण्ड्य ब्राह्मणं वा पंचविंश ब्राह्मणं, षड्विंश ब्राह्मणं, मंत्र ब्राह्मणं, देवता ब्राह्मणं वा आर्षेय ब्राह्मणं, सामविधान ब्राह्मणं, संहितोपनिषद ब्राह्मणं, वंश ब्राह्मणस्य सम्बन्धः कौथुम शाखया साकं विद्यते। अनेन प्रकारेण तत्र सामवेदस्य ये शाखाः सन्ति तस्मिन् विषये मया उक्तम्। इदानीं प्रतिपाद्य विषये यदि वयं पश्यामः, सामवेदस्य मुख्य विषय वर्तते उपासना। अस्मिन् वेदे मुख्यरूपेण अग्नि, इंद्र, सोमादि देवैः सह सम्बन्धाः मन्त्राः सन्ति। तत्र कथं सामवेदस्य महत्त्वम् इत्युक्ते एकेन पदेन एव तत्र वक्तुम् इच्छामि। साम्ना सोम प्राप्तिः। सोम इति शब्दस्य मया अर्थ इतः पूर्वं मया कृतं। सोम इति शब्दस्य अर्थ भवति वीर्यं, सोम इति शब्दस्य अर्थ भवति शक्तिः वा क्रियाशीला शक्ति। सोम इति शब्दस्य अर्थ भवति
तत्र ब्रह्म सोम इति शब्दस्य अर्थो भवति अन्नं सोम इति शब्दस्य अर्थो भवति चंद्रमा शिथिलता उदारता सर्वमेव सोम इति शब्देन ज्ञायते अत्रापि साम्ना सोम प्राप्तिः सोमनाथ देवः तस्य प्राप्तिरेव यदि भवति चेत् तर्हि साम्ना सामवेदेन एव भवितुं शक्यते एतदर्थं सोमनाथः तत्र सोम शक्तिः स्वरूपः तत्र सोमनाथ तत्र प्रभासक्षेत्रे विराजन्ते तत्र मनसः कारको एवं देवः तस्य उपासना सामगानेन एव भवितव्यम् इति जीवपुरुषाः निवेद्यन्ते अर्थात सामगान माध्यमेन एव तत्र सौम्य गुणानामपि अर्थात वा सोमरसस्य वा सोमस्य प्राप्तिर्भवति अर्थात ब्रह्मस्य प्राप्तिर्भवति तत्र कथं तत्र मुख्य प्रतिपाद्य विषय किम् इत्युक्ते सोम सोमरस सोमपान सोमजाग सोमस्य महत्व सोमस्य संपादनं सोमस्य अन्वेषणम् एवं मुख्य रूपेण सामवेदे दृश्यते अत्र महोदयाः एवं जी जी अत्रैव उपसंहारं अग्रे चालयामः एवं उपसंह्रियताम् उपसंहारः करिष्यामः एवमेव यद्यपि अथर्ववेदोपि अवशिष्टमस्ति सामवेदोपि अवशिष्टमस्ति परन्तु किम् अस्ति यतो समयोपि सञ्जातः इदानीं साक्षात् अथर्ववेदस्य अपि यदि वयं चिन्तयामः अथर्ववेद तु भवति एव ब्रह्मवेदः तत्र सर्वेषु वेदेषु तत्र अथर्ववेदस्य प्राथम्यता दृश्यते किमर्थम् इत्युक्ते अथर्ववेदे लौकिकविषयाः तत्र तु ऐहिक आमुष्मिक उभयविध विषयाः तत्र वर्तन्ते यतोहि आध्यात्मिक आदिभौतिक आदिदैविक सर्वेषां तत्त्वानां मूलं तत्र जानि तत्त्वानि सर्वत्र दृश्यन्ते तानि सर्वाणि एव तत्त्वानि तत्र अथर्ववेदे एव दृश्यन्ते भवतु आदिभौतिक प्रकरणं यदि वयं पश्यामः तत् राज्यवर्णनं राज्यशासनं संग्रामं शत्रुवाहनं सर्वमेव तत् दृश्यते आध्यात्मिक दृष्ट्या तत्रापि अथर्ववेदस्य वर्णनं ब्रह्मवेद अथर्ववेदस्य अपर नाम वर्तते ब्रह्मवेद अंगिरावेद अग्निवेद अर्थात अनेन स्पष्टं भवति ब्रह्म आध्यात्मिक दृष्ट्यापि अस्ति वेदस्य महत्त्वं दृश्यते आदिदैविक दृष्ट्या यदि वयं पश्यामः नानाविधानां देवानां नानाविधानां यज्ञानामपि विषये तत्र चर्चा वर्तते अथर्ववेदस्य सूक्तेषु कथं तत्र आदिभौतिक दृष्ट्यापि भेषज सूक्तं वर्तते आयुष सूक्तं पौष्टिक सूक्तं प्रायश्चित्त सूक्तं स्त्रीकर्म राजकर्म बहुविधाः तत्र विषयाः तत्र वर्तन्ते अल तत्र रोगाणां प्रशमनाय यद्यपि अथर्ववेदस्य उपवेदः आयुर्वेदः नास्ति अथर्ववेद ऋग्वेदस्य उपवेदः आयुर्वेदः अस्ति परन्तु अथर्ववेदे आयुर्वेद दृष्ट्या यदि वयं पश्यामः अथर्ववेदे प्रायतः रोगाणां निराकरण प्रसंगे तत्र बहवः विषयाः बहवः मंत्राः दृश्यन्ते परन्तु तर्हि कथं मनसि जिज्ञासा आगच्छति प्रश्नः आगच्छति यदि अथर्ववेदे तत्र प्रायतः मंत्राः दृश्यन्ते औषधिपरक मंत्राः दृश्यन्ते तर्हि आयुर्वेदः किमर्थम् अथर्ववेदस्य उपवेदः न जातः तत्र किमर्थम् ऋग्वेदस्य उपवेदः इति प्रश्नः आगच्छति नहि यतोहि अथर्ववेदे रोगाणां निदानपर्गमन्त्राणां तत्र चर्चा श्रूयते परन्तु ऋग्वेदे रोग कथं न भविष्यति रोगं तत्र अस्माकं वयं कथं सुस्था भवामः तत्र के उपायाः अवलम्बनीयाः तदर्थमेव उपायाः दृश्यन्ते अत्र उपचार प्रसङ्गः भवति तत्र तु निराकरण तत्र पूर्वमेव कथम् अस्माकं शरीरं सुस्थं भवति तदर्थं के नियमाः वा के नियमाः परिपालनीयाः तदर्थमेव व्याख्या वर्तते एतदर्थं तत्र ऋग्वेदस्य उपवेदो आयुर्वेदो वर्तते अथर्ववेदस्य न ऋग्वेदस्य अथर्ववेदस्य एक एव यदि वयं अपरं तत्त्वं यदि वयं पश्यामः भूमिसूक्तं माता भूमि पुत्रोऽहं पृथिव्याः पर्यावरण दृष्ट्या अथर्ववेदस्य महत्वपूर्णं स्थानं विद्यते माता भूमि पुत्रोऽहं पृथिव्याः तत्रापि प्रथममन्त्रे कथयति तत्र राष्ट्रस्य संरक्षणे के पृथिवीं धारयन्ति तत्र कथयति यज्ञ प्रथम मंत्र मया विस्मृतम्
पृथिवीं ते धारयन्ति। अस्तु, अनेन प्रकारेण तत्र यज्ञ सत्य बृहत् धर्म इति यज्ञं धारयन्ति इति तत्र चर्चा वर्तते। अनेन प्रकारेण तत्र सत्यं बृहदुग्रं दीक्षा तपो ब्रह्म यज्ञं पृथिवीं धारयन्ति। अर्थात पृथिव्याः धारणे सत्यं बृहत् उग्रं दीक्षा तप यज्ञ एते गुणाः पृथिवीं धारयन्ति। निष्कर्ष रूपेण वक्तुम् इच्छामि, अस्माकं वैदिक साहित्यम् अस्माकं वैदिक साहित्यं तत्र विश्व कल्याणाय एव प्रवर्तते। एतदेव उक्त्वा तत्र विरमामि। नमो नमः, सर्वेभ्यो नमो नमः। अत्र श्री दरभंगा संस्कृत विश्वविद्यालय पक्षतः आयोजिते अस्मिन् कार्यक्रमे मम भागग्रहणं जातम्। एतदर्थम् अहं धन्यताम् अनुभवामि। तत्र साधुवादं च वितनोमि। अस्मिन् कार्यक्रमे अस्माकं मित्रवर्याः उपस्थिताः सन्ति, यदुवीर शास्त्री महोदयाः, तेषां कृते अपि तत्र आभार भावं प्रकटयामि, नमस्करोमि। सर्वेभ्यो नमो नमः। जी, अल्पीयसा कालेनैव वैदिक वाङ्मय वर्ण विषयाः भवद्भिः अत्र चर्चिताः। सर्वेपि विषयाः प्रायः भवद्भिः अत्र उपस्थापिताः। वस्तुतस्तु अल्पीयसा कालेन सर्वे विषयाः अत्र वक्तुम् अशक्याः, तथापि ये मुख्याः विषयाः तत्र अत्र चर्चिताः एव। अत्र किं भवति, प्राग्विद्यावारिधि षाड्मासिक कार्यक्रमे स्मरणात्मिकाः कक्षाः भवन्ति। तत्र एकस्यां होरायां न केनापि सर्वं पाठयितुं शक्यते, केवलं स्मरणमेव भवति। तेन तेषां तत्र दृष्टिः गच्छेत्, के विषयाः निबद्धाः सन्ति, वयं तत्र शोधकार्यं कर्तुं पारयामः। किन्तु आचार्यैः अत्र सर्वेपि विषयाः प्राधान्येन उपवर्णिताः। अतः अहं कार्यक्रमपक्षतः आधमर्ण्यं प्रकटयामि। परमवैदिकाः तेषां चरणकमलयोः साष्टाङ्गप्रणामान् अपि निवेदयामि। ते अत्र आगत्य अस्माकं छात्रान् बोधितवन्तः, अतः पौनः पुन्येन धन्यवादान् च समर्पयामि। इदानीं यदि छात्रेषु जिज्ञासा अस्ति चेत् तर्हि प्रकटयितुं शक्नुवन्ति। धीरज, पृच्छतु धीरजः। हरि ओम्। वदतु। नमो नमः आचार्य। नमो नमः। मम एका जिज्ञासा वर्तते यत् ऋग्वेदस्य वर्णन काले भवद्भिः उक्तं यत् सृष्टेः मूलं कारणं वा मूले अग्नितत्त्वं प्रथमम्। हरि ओम्। क्षणं ते म्यूट् सन्ति, अन्म्यूट् कुर्वन्तु आचार्यः। एवं श्रूयते। अस्तु, हरि ओम्। नमो नमः। धीरज प्रश्नातैः अवगतः। श्रूयते। कथम् इत्युक्ते तत्र सृष्टेः कारणं जलमपि अस्ति।